श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। श्रीमद्भागवते तृतीयस्कन्धे चतुर्थोऽध्यायः। उद्धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया विभ्रंशितज्ञाना दुरुक्तैर्मर्मपस्पृशुः। उद्धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया विभ्रंशितज्ञाना दुरुक्तैर्मर्मपस्पृशुः। तेषां मैरेयदोषेण विषमीकृतचेतसां निम्लोचतिरवावासीद् वेणूनामिव मर्दनम्। भगवान् स्वात्ममायाया गदिं ताम् अवलोक्य सः सरस्वतीम् उपस्पृश्य वृक्षमूलम् उपाविशत्। अहं चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीं त्वं प्रयाहीति स्वकुलं सञ्जिहीर्षुणा। अथापि तदभिप्रेतं जानन्नहमरिन्दम पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः। अद्राक्षम् एकमासीनं विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतम् अकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वाम ऊरावधिश्रित्य दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितार्भगाश्वत्थम् अकृशं त्यक्तपिप्पलं। तस्मिन् महाभागवतः द्वैपायनसुहृत्सखा लोकान् अनुचरन् सिद्धः आससादयदृच्छया। तस्यानुरक्तस्य मुनेर्मुकुन्दः प्रमोदभावानदकन्थरस्य आशृण्वतो माम् अनुरागहास समीक्षया विस्रमयन् उवाच। श्रीभगवान् उवाच वेदाहमन्तर्मनसीप्सितं ते ददामि यत्तत् दुरवापमन्यैः। सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसोत्वयेष्टः। स एष साधोचरमो भवानाम् आसादितस्ते मदनुग्रहो यत्। यन्मां नृलोकान् रह उत्सृजन्तं दिष्ट्या ददृश्वान् विशदानुवृत्त्या। पुरा मया प्रोक्तम् अजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति। इत्यादृदोक्तः परमस्य पुंसः प्रदिक्षणानुग्रहभाजनोऽहं। स्नेहोत्तरो मा स्खलिताक्षरस्तं मुञ्चन् शुचः प्राञ्जलिराबभाषे। कोऽन्वीशते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुष्वपीह। तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिषेवणोत्सुकः। कर्माण्यनीहस्य भवो भवस्य ते दुर्गाश्रयोधारिभयात् पलायनं। कालात्मनो यत्प्रमदायुताश्रयः स्वात्मन् रतेः खिद्यति धीर्विदामिह। मन्त्रेषु मां वा उपहूय यत्त्वम् अकुण्ठिताखण्डसदात्मबोधः। पृच्छेः प्रभो मुग्ध इवाप्रमत्तः तन्नो मनो मोहयतीव देव। ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम्। अपि क्षमं नो ग्रहणाय भर्तः वदाञ्जसा यद्वृजिनं तरेम। इत्यावेदिदहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिं। स एवमाराधितपादतीर्थात् अधीततत्त्वात्मविबोधमार्गः। प्रणम्य पादौ परिवृत्य देवम् इहागतोऽहं विरहातुरात्मा। सोऽहं तद्दर्शनाह्लाद वियोगार्तियुतः प्रभो गमिष्ये दयितं तस्य बदर्याश्रममण्डलं। यत्र नारायणो देवः नरश्च भगवान् ऋषिः। मृदुतीव्रं तपोदीर्घं ते पाते लोकभावनौ। श्रीशुक उवाच इत्युद्धवादुपाकर्ण्य
सुहृदां दुस्सहं वधं ज्ञानेनाशमयत्क्षत्ता शोकमुत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विश्रम्भादभ्यथत्तेदं मुख्यं कृष्णपरिग्रहे। विदुर उवाच ज्ञानं परं स्वात्मरः प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोर्हति यद्धि विष्णोः भृत्या स्वभृत्यार्थकृतश्चरन्ति। उद्धव उवाच ननु ते तत्त्वसंराध्य ऋषिः कौशारवोऽन्ति मे साक्षात् भगवतादिष्टो मर्त्यलोकं जिहासता। श्रीशुक उवाच इति सह विदुरेण विश्वमूर्तेः गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिने यमस्वसुस्तां समुषित औपगविर्निशां ततोगात्। राजोवाच निधनमुपगदेषु वृष्णिभोजेषु अधिरथयूथपयूथपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यत् हरिरपि तत्यज आकृतिं त्र्यधीशः। श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संहृत्य स्वकुलं नूनं त्यक्ष्यन् देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाद्धा सम्प्रत्यात्मवतां वरः नोद्धवोऽन्वपि मन्यूनः यद्गुणैर्नार्दितः प्रभुः अतो मद्वयुनं लोकं ग्राहयन्निह तिष्ठतु। एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽप्युद्धवात् श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोध प्रेम विह्वलः कालिन्द्याः कतिभिः सिद्ध अहोभिर्भरतर्षभः प्रापद्यद स्वसरितं यत्र मित्रासुतो मुनिः। कालिन्द्याः कतिभिः सिद्ध अहोभिर्भरतर्षभः प्रापद्यद स्वसरितं यत्र मित्रासुतो मुनिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।